कालस्तमे अग्निष्टमे खन्मस्तमे अर्कष्टमे सूर्यस्तमे प्राणस्तमे स्वमे हस्तमे पृथिवी हवे गतिष्ठा श्रीगतिष्ठमे दोस्तमे सुपरि रंगयोतम इंद्रस्तमे समे बृहस्पतिष्टम इंद्रस्तमे मित्रस्तम इंद्रस्तमे वरुणस्तम इंद्रस्तमे त्वष्टातम इंद्रस्तमे धातातम इंद्रस्तमे विष्णुस्तम इंद्रस्तमे श्विनौ स्वाहा नृत्यभे स्वाहा विष्णवे मृत्युर्मे पाहि शिवो सर्वामृत्युर्नश्यतो इदमानस्यायुर्वर्धताम् लग्ना विष्णो सजोष सेवावर्धन्तु आङ्गिरः किम्नैर्वादेभिरागतम् राजस्तमे प्रसवस्तमे प्रयदिष्टमे प्रचदिष्टमे धीतिष्टमे क्रतुष्टमे स्वरस्तमे श्लोकस्तमे श्रावस्तमे सुषदिष्टमे ज्योतिष्टमे सुमस्तमे प्राणस्तमे मानस्तमे ज्ञानस्तमे दोस्तमे चित्तञ्चमाधीनञ्चमे वाक्तमे मनस्तमे रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिव्येषामन्मन्वादो वर्षमिषमस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोऽर्धं भोजं मे ददामि यदामहे सुगन्धिं पुष्टिवर्धनम् उद्धारकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् हरिणो रुद्रस्य हेतुर्वृणक्वपरितयतनयाय मृडयाय शिवो सुमना भव हरणे वृक्षाय धन्यदाय वृत्तिं वसानाशरपिनाकं विप्रदागैर्दविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुंहेतजोन्यानि सहस्रशो ये रुद्रा अधिभूम्या तेषागुं सहस्रयोजने वधन्मानि तन्मसि अस्मिन्न हत्यन्नवेन्तरिक्षे भवाधि नीलग्रीवाश्चितिकण्ठाः शब्दाधराक्षमाधरा नीलग्रीवाश्चितिकण्ठानि बभू रुद्रा उपसृताः ये वृक्षेषु तस्मिन् जरा नीलग्रीवा विलोहिताः ये भोगानामधिपतयो विशिखासत्त्ववर्तिनः ये अन्येषु ये पथान्मधिरक्षय ऐलभृताय व्युधः ये तीर्थानि प्रचरन्ति सुकामन्दो निशम्निणः नमहामि भक्तेभ्यः स्वामे अन्धवस्पते दरिद्रन्नीललोहिता येषां पुरुषाणां येषां पशूनां नाभेर्मा रोमो येषां किञ्चनाममत् राजे रुद्रशिवा तनो शिवा विष्णुसज्ञाय पर्याय धनमो धृष्टाय धनमो दोदाय अप्रहृताय धनमान् शंसने क्लेशु नमस्तीक्ष्णे वेदायुधने नमस्वायुधाय सुधन्मने नमस्कृत्यामो प्रस्वाय वामनाय नमो बृहते धवरजीयसे नमो वृद्धाय संवर्धने नमो अग्र्याय प्रथमाय नमो आसने चातिराय नमः शीघ्राय शीघ्राय नमः ओम्याय नमः संज्ञाय नमः स्रोतस्याय तद्वीर्याय नमो नमस्तक्षभ्योऽर्धकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारे नमो लभ्यतास्तत्त्वा सर्वनसृजनायं किञ्च निलयनञ्च विज्ञानञ्च सत्यजक्षते सत्येषश्लोको भवति सत्त्वा इदमग्रगतो भवति वैष एतस्मिन्मुदरमन्तरं कुरुते तस्य भयं भवति भयं विदुषो मन्वानस्य सत्येषश्लोको भवति ईशास्मात् मानः पवते ईशास्मादग्निश्चेन्द्रश्च प्रत्युत्थावति पञ्चम इति सैषान्द्रस्य मीमांसा भवति अस्य यजुरेव शिरः दक्षिणः पक्षः वामोत्तरः पक्षः आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा श्लोको भवति यतो विद्वान् अस्येष देव शारीर ज्ञानं यज्ञं तनुते
तस्मात् विज्ञानमयायोऽन्तర आत्मानन्दमयः तेनैष पूर्णः एष पुरुषमिध एव तस्य पुरुषमिधतात् भूतानि जायन्ते अन्यन्नेन वर्धन्ते अद्यतेऽस्ति च भूतानि आनन्दरुच्यत इति तस्माद्वा एतस्मादन्नरसमयात् योऽन्तර आत्मा प्राणमयः तेनैष पूर्णः एष पुरुषमिध एव तस्य पुरुषमिधता वयं पुरुषमिधः तस्य प्राण एव शिरः ज्ञानो दक्षिणः पक्षः अपान उत्तरः पक्षः आकाश आत्मा पृथिवीपुच्छं प्रतिष्ठा एष श्लोको भवति प्राणं देवाननुप्राणं रक्षस्य रेरिवा कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि विष्णुं समर्कसं सुमेधा अमृतोक्षितः वित्रिशङ्कोर्वेदानोच्चेन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यां न प्रमदितव्यम् एव पितृकार्याभ्यां न प्रमदितव्यानि योगितराणि ये चास्मच्छ्रेयागुषो ब्राह्मणाः येषान्द्रयासनेन प्रश्वसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् प्रिया देयम् प्रिया देयम् संविदा देयम् अभयदितेन तथा तत्र वर्तेताभ्याख्यादेषु एकत्र ब्राह्मणाः सम्मर्षिणः आयुक्तादेषु वर्तेता एष आदेशः एष उपदेशः एषायक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् अन्नमवादिशम् सत्यमवादिशम् अन्मावीत भक्तारमावीत भक्तारम् ॐ शान्ति शान्ति शान्तिः शन्नो मित्रश्यं वरुणः शन्नो भवद्वर्यमा शन्न इन्द्रो बृहस्पतिः नो विष्णुरुक्रमः नमो ब्रह्मणे देवायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु वक्तारमवतु अवतु मां वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ सहना भवतु सहनो भुनक्तु सुवरित्यादित्यः इति चन्द्रमाः चन्द्रमसा वावसः तस्मिन् सहस्रशाखे भगवाहन्मयमृते स्वाहा यथा वप्रवतायन्ति यथा मासाहच्चरम् एवं मां ब्रह्मचारिणः करायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाभाहि प्रमापद्य स्वाहा दिवा एतास्तिस्रो व्याहृदयः आसानोऽस्मैतान् चतुर्थी आहाचमस्य प्रवेदयति उत्तररूपम् आकाशः सन्धिः आयुस्फूर्ध्वरूपम् आदित्य उत्तरं धानम् इत्यधिज्योतिषम् अथाधिविद्यम् आचार्यः पूर्वरूपम् अन्तेवास्युत्तररूपम् विद्यासन्धिः सन्धिः अजननगो सन्धानम् इत्यधिप्रजम् अथाध्यात्मा अधराहमपो एवमेका महासमूहिता व्याख्याता भेदा धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्यो
చక్రవర్తునుషాయ సార్వభౌమాయ మంగళం మంగళం విఘ్నరాజాయ మంగళం హరసూనవే మంగళం శూర్పకర్ణాయ విఘ్నహంత్రే శ్రీమంగళం మంగళమహానీరాజనిబంధనశయామి నీరాజనందం శుద్ధాంజలిపదం జలేన వివందనం అక్షతేన వివందనమస్తేర నేత్రరక్షాంధారయామి ఓం శ్రీం హ్రీం క్లీం గ్లౌం నమదే వరద సర్వజనమే వశమాయ స్వాహ ఓం శ్రీం హ్రీం క్లీం నమదే వరద సర్వజనమే వశమాయ స్వాహ ఓం శ్రీం హ్రీం క్లీం గ్లౌం నమదే వరద సర్వజనమే వశమాయ స్వాహ ఓం శ్రీం హ్రీం క్లీం గ్లౌం నమదే వరద సర్వజనమే వశమాయ స్వాహ మహాగణాధిపతి మహానానావిధ ఋతుకాలోద్భవపరిమళపత్ర పుష్పాంజలిర్ప్యామి ధూపమాఘ్రాపయామి వనస్పతిర్వదయదిభ్యై నానాగంధై సంయుత ఆఘ్రయ సర్వదేవానాం ధూపోऽहं प्रतिगृह्यतां धूपमाघ्रापयामि साध्यमेकार संयुक्तं महिर्णा ज्वलितां प्रियम् गृहारमङ्गलं दीपं त्रैलोक्यतिमिरावः साक्षात् प्रत्यक्षदीपं दर्शयामि धूपदीपान्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यार्थं फलनिवेदनं ఏదైనా ఒకటి పన్ను అన్న ఉల్టయ్యా अन्ते शुद्ध आचमनीयं समर्पयामि रक्षान्धारयामि नमस्करोमि नमः पार्वती सुतये हर महादेव शिवो गजानन भगवान भोगी भले सकर्पूरे पूजयामि ओम कपिलाय सुतयज्ञ विभूषिताय गौरी सुताय गणनाथ नमो नमस्ते महागणाधिपतये नमः ध्यायामि विद्युद्दाम समप्रभां मृगपतिस्कन्धस्थिलाभीषणा हस्तैश्चक्रगदासिकेन विशिखां चामुण्डन्तर्जनीं विभ्राणामणरात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे गणेशाम्बिकाभ्यां नमः ध्यायामि गणेशाम्बिकाभ्यां नमः आवाहयामि गणेशाम्बिकाभ्यां नमः गणेशाम्बिकाभ्यां కూడా చూస్తే ఆ పూజ పూర్తయిన తర్వాత స్వామివారి అనుగ్రహం మనందరి మీద ఉంటుందని కోరుకుంటూ ఇప్పుడు కార్యక్రమం ప్రారంభం చేస్తున్నాం. ఓం శ్రీ స్వామి శరణమయ్య
नमः पार्वतीपतये हर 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 महादेव चोर चोर भय भय परिहार परिहार द्वारा द्वारा सर्वेषां ग्राम ग्राम निवासिनां सुखजीवन सिद्ध्यर्थं सस्यश्यामल अभिवृद्धि अर्थम अतिवृष्टि अनावृष्टि निवारण द्वारा सुवृष्टि अन्न समृद्धि अर्थम वर्षे प्रयुक्त श्री अय्यप्प स्वामिनः चतुर्दश वार्षिक उत्सव आख्यम कर्म करिष्यमाणः तथा च अन्योन्य ब्राह्मण सहायेन पंच उपनिषत् द्वारा अय्यप्प स्वामिनः अभ्युदय अर्थंच आयुः काम्यार्थ फल सिद्ध्यर्थं महाजनैः सह स्वस्ति पुण्याः वाचन आख्यम कर्म करिष्यमाणः आदौ निर्विघ्नेन परिसमाप्ति अर्थम कलश गणाधिपति पूजनं च करिष्ये प्रदेशे कृष्णागोदावयोर्मध्ये देशे अय्यप्प स्वामी देवालये समस्त देवताः ब्राह्मणानि हरगुरुदेवतन्निधौ अस्मिन् वर्तमानं व्याहारिकाक्रमाणेन प्रभवादि संवत्सराणां मध्ये स्वस्ति श्री विश्वावसुनाम संवत्सरे उत्तरायणे अस्यां वर्तमानायां शुभतिथौ श्री परमेश्वर उद्दिश्य श्री परमेश्वर प्रीत्यर्थं श्रीमान नाना गोत्राणां नाना वंशानां नानानां धेजानां च यजमानानां सर्वेषां सहकुटुम्बानां అందరూ కూడా చెప్పండి अस्माकं सह कुटुम्बानां क्षेम स्थैर्य वीर्य विजय अभय आयुरारोग्य ऐश्वर्य अभिवृद्धि अर्थम धर्मार्थ काममोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं मम जन्म प्रभृति एतत्क्षण पर्यन्तं मध्ये वर्तिनिकाले बाल्य कौमार रहसि प्रकाशे च ज्ञानतः अज्ञानतश्च चिरकाल अभ्यस्तानां बहूनां बहुविधानां सर्वेषां आपानां अर्थं मम सहकुटुम्बानां सबान्धवानां साश्रित वर्गाणां सर्वेषां जन्मलग्न अशात् जन्मराशि वशात् नामलग्न अशात् नामराशि वशात् जन्मांश वशात् नामांश वशात् अंगग्रह वशात् भावग्रह वशात् लग्न होरा द्रेकाण नवांश द्वादशांश त्रिंशांश त्रिंशदंश वशात् जातकचक्र वशात् ये ग्रहाः अरिष्ट स्थानेषु स्थिताः
पूजिताः तैस्तैः क्रियमाण करिष्यमाण वर्तमान वर्तिष्यमाण सूचित भावित आगामि दुष्ट अरिष्ट परिहार द्वारा सततं शुभ एकादश स्थान फल सिद्ध्यर्थं मम ओम माधवाय स्वाहा ओम गोविंदाय नमः विष्णवे नमः वसुदेवाय नमः विक्रमाय नमः वनाय नमः नागेन्द्राय नमः श्रीकेशाय नमः पद्मनाभाय नमः गोविंदाय नमः संकर्षणाय नमः वासुदेवाय नमः अर्जुनाय नमः नरकाय नमः पुरुषोत्तमाय नमः धोक्षदाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः जय कृष्णाय नमः देवताभ्यो नमः देवाभ्यो नमः ग्रामदेवताभ्यो नमः देवताभ्यो नमः देवताभ्यो नमः हरसुतायप्प स्वामिने नमो नमः देवो भव आचार्य देवो भव अतिथि देवो भव महाजनेभ्यो ब्राह्मणदेव्यां विष्णुं जगन्नं जगद्भयं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके त्र्यम्बके देवी नारायणी बट्टे वयसुలో రాలేదు